వెల్కమ్ టు ఈపీజీ పాఠశాల. ఈపీజీ పాఠశాలాయాం సమేభ్యः మహద్భ్యः హార్దం స్వాగతం బ్రూమः. సంప్రతి లఘుశబ్దేందుశేఖరే స్త్రీప్రత్యయ అవిర్భావప్రకరణం సమాశ్రిత్య యత్ దశమం పత్రం వర్తతే తత్ర స్త్రీప్రత్యయప్రకరణ సంబద్ధః పంచ ఇత్యాదౌ టాబ్ంగీపోర్వారణం ఇత్యంశః తథా మనః అనోబహూరేః ఇది సూత్రద్వయ విచారశ్చ ఇతి ఏనం అంశం ఆశ్రిత్య పాఠః ప్రచలిష్యతి. అస్య పాఠస్య ముఖ్యాః అంశాः సంతి యథా ప్రస్తావన, ఉపోద్ఘాతః, పంచ ఇత్యత్ర టాబ్ంగీపోర్వారణం, దీక్షితమత ప్రదర్శనం, తన్నిరాకరణం, బాధ్య సామాన్యచింతాశ్రయణే ప్రమాణం, న షట్స్వస్రాదిభ్యైతి సూత్రస్థ భాష్య పరిశీలనం, మనః ఇది సూత్రస్య వ్యాఖ్యానం, తథా అనోబహూరిః ఇది సూత్రస్య వ్యాఖ్యానం, అంతే పాఠస్య సారః ఇత్యేతే అంశాः అత్ర ప్రాధాన్యం భజంతే. అతీతే పాఠే ఆదౌ పాదోన్యతరస్యాం ఇది సూత్రార్థः విచారితः. తత్ర సూత్రస్య లఘువ్యాఖ్యానం లఘుశబ్దేందుశేఖరరీత్యా తదర్థస్య వర్ణితः. తతః పరం టాబృచి ఇది సూత్రార్థः విచారితः. తస్మిన్ అవసరే శేషాద్విభాషా ఇది సూత్రస్థ భాష్యగ్రంథः విస్తరేణ పరిశీలితः. తతః పరం జ్ఞాప్రాతిపదికాత్ ఇది సూత్రస్థ భాష్య ప్రామాణ్యేన టాబృచి ఇది సూత్ర ప్రత్యాఖ్యాన ప్రకారः వర్ణితः. సూత్ర ప్రత్యాఖ్యానపక్షే ప్రాప్తాః దోషాశ్చ వారితాః. సంప్రతి అద్యతనే పాఠే పంచ ఇత్యత్ర స్త్రియాం ప్రాప్తయోః టాప్ ङीप् ఇతి ప్రత్యయయోః వారణప్రకారः విచార్యతే. అత్ర టాబ్ంగీపోర్విచారణక్రమే దీక్షితానాం ఆశయః నిరూప్యతే. న షట్స్వస్రాదిభ్యై ఇత్యత్ర బాధ్య సామాన్యచింతాపక్షాశ్రయణం విచార్యతే. దీక్షితమత నిరాకరణ పూర్వకం పంచే ఇత్యత్ర టాబ్ంగీపోర్వారణ ప్రకారः నాగేశోపాధ్యాయైః ప్రకారాంతరేణ ప్రదర్శయిష్యతే. తదనంతరం మనః ఇది సూత్రస్య అనోబహూరేః ఇది సూత్రస్య చ అర్థవిచారः కరిష్యతే. అంతే పాఠస్య సారः ఇత్యేతే అంశాः అద్యతనే పాఠే ప్రస్తోష్యంతే. ఆదౌ పంచ ఇత్యత్ర కించిత్ ప్రక్రియాం ప్రదర్శయామः. నకారాంతః త్రిషు లింగేషు సమానరూపः పంచన్ శబ్దः. తస్మాత్ పంచన్ శబ్దాత్ ప్రథమా బహువచనే ఏవం ద్వితీయా బహువచనే చ సోజసమోట్ ఇత్యాదినా సూత్రేణ జస్ ప్రత్యయః షస్ ప్రత్యయశ్చ క్రియతే. తదనంతరం ష్నాంతా షట్ ఇది సూత్రేణ శాంతానాంతాజ సంఖ్యా షట్ సంజ్ఞా స్యాత్ ఇది పంచన శబ్దస్య నకారాంత సంఖ్యా వాచిత్వేన షట్ సంజ్ఞా అస్తి. తేన షడ్భ్యో లుక్ షడ్భ్యః పరయోః జస్ శసోః లుక్ స్యాత్ ఇది సూత్రేణ జస్ ప్రత్యయస్య ఏవం షస్ ప్రత్యయస్య చ లుకి. తతః నలోపః ప్రాతిగాంత సూత్రేణ నకారస్య లోపే పంచ పంచ ఇత్యామరీత్యా జసి శసి చ సమానం రూపం. అత్ర ప్రశ్నః అత్రారభ్య స్త్రీ ప్రత్యయ ప్రకరణ సంబద్ధः విచారः ఆయాతి. యదా జస్ శసోః లుక్ కృతः పంచన్ ఇది నాంతం వర్తతే ప్రాతిపదికం. తేన వృణ్యేభ్యో ङीप् ఇది సూత్రేణ స్త్రియాం ङीप् కుతో నాస్తి. నామ
नकारस्य लोपः यदा न कृतः पञ्चन्निति नकारः यदा श्रूयते नकारान्तमिदं प्रातिपदिकमिति हेतोः ऋण्येभ्यो ङीपिति सूत्रेण ङी प्रत्ययः प्राप्नोति। अनन्तरं नैव नकारः लुप्यते किल इत्युक्ते नलोपोत्तरं यदि नकारस्य लोपः क्रियते नलोपप्रातिपदिकसूत्रेण अकारान्तः भवति नाम अदन्तः पञ्च इति। अतः अजाद्यतष्टापिति सूत्रेण टा प्रत्ययश्च प्राप्नोति। एतावत् किं जातं सति नकारे उर्ण्येभ्यो ङीपिति सूत्रेण ङी प्रत्ययः प्राप्नोति पञ्चन् शब्दात्। नकारस्य लोपे अदन्तताम् आश्रित्य टा प्रत्ययः प्राप्नोति अजाद्यतष्टापिति सूत्रेण। अनया रीत्या टाप् ङीप् इति प्रत्ययद्वये प्राप्ते न षट्स्वस्रादिभ्यः षट्संज्ञकेभ्यः स्वस्रादिभ्यश्च ङीप् टापौ न स्तः इति। अत्र पञ्चन् शब्दस्य षट्संज्ञा अस्ति इति हेतोः षट्संज्ञाप्रयुक्तः निषेधः अत्र प्रवर्तते, तेन टापपि न प्रवर्तते ङीपपि नास्ति। अत्र प्रश्नः भोः यदा तु पञ्चन् शब्दे जस्य शसोः लुकि सति नकारः यदा लुप्तः नलोपः प्रातिपदिकसूत्रेण तत्र नकारः नास्ति। नकार अभावे षट्संज्ञापि नास्ति। कुतः शान्ता नान्ता च संख्या षट्संज्ञा। यदा नकारः लुप्तः प्रातिपदिके नान्तत्वं नास्ति इति हेतोः षट्संज्ञा न। यदा षट्संज्ञा नास्ति तत्र न षट्स्वस्रादिभ्यः सूत्रेण कथं वा निषेधः वक्तुं शक्यते इति आक्षेपः। समाधानोच्यते सत्यं भोः किन्तु श्नान्ताषडिति सूत्रेण षट्संज्ञायां कर्तव्यायां न लोपः सुप्स्वरसंज्ञा तुग्विदिषु कुर्ति इति सूत्रेण नकारस्य लोपः असिद्धः। नाम लुप्तोपि नकारः असिद्धवत् भवति, अप्रवृत्तवत् भवति। नाम नकारः श्रूयते। यदा नकारः श्रूयते नान्तत्वात् श्नान्ता षट्संज्ञा अस्ति। यदा षट्संज्ञा अस्ति न षट्स्वस्रादिभ्यः सूत्रेण तत्र निषेधः ङीप् निषेधः अवश्यं प्रवर्तते। तेन नान्तत्वात् षट्संज्ञा भवति, तन्निमित्तकः निषेधस्य भवति। अत्र नागेशोपाध्यायाः अभिप्रयन्ति असिद्धत्वादिति। आपः परिगणिते स्वभावात् न तत्र नलोपासिद्धत्वम् इदञ्च कार्यकालपक्षे। नाम कौमुद्यां नलोपसुप्स्वर इत्यसिद्धत्वात् इत्युक्तं तद् आप असिद्धत्वादिति इत्युक्ते तं प्रतीकमाद यत्र व्याख्या क्रियते। अतः यदा कदापि ग्रन्थस्य पाठः भवति चेत् कौमुदी पार्श्वे स्थापनीया एव। एवं प्रौढमनोरमा यदि पठ्यते यदा पठ्यते अवश्यं कौमुदी पार्श्वे भवेदेव, बुद्धौ वा भवेत्। अतः आपः परिगणिते स्वभावात् तत्र न लोपासिद्धत्वम् इदञ्च कार्यकालपक्षे। अयं निषेधः प्रियपञ्च नाम अयं निषेधः इत्युक्ते न षट्स्वस्रादिभ्यः ङीप् टापोर्निषेधः प्रियपञ्चा द्रौपदी इत्यादौ तदन्तेपि स्त्रियां यत् प्राप्नोति तन्न इत्यर्थात् अनमुपधा लोपिनोऽन्यतरस्यामिति ङीपपि न इति बोध्यं ध्वनितं चेदं भाष्ये इति नागेशोपाध्यायाः वदन्ति। तेषामयम् आशयः। अत्र प्रश्नः पञ्च इत्यत्र नलोपस्य असिद्धत्वात् नान्तत्वेन कथं टापः प्राप्तिः इति। ङी प्रत्ययः प्राप्नोति सत्यम्, असिद्धत्वे नाम नकारः श्रूयते, तेन नान्तत्वमाश्रित्य ङी प्रत्ययः प्राप्तः ऋण्येभ्यः तस्य निषेधः वक्तुं शक्यते। किन्तु यदा नान्तः भवति अदन्तता नास्ति। अदन्तत्वाभावे अजाद्यतष्टाप् इति सूत्रेण कथं वा तत्र टाप् प्रत्ययः प्राप्नोति। यतोहि अदन्तादेव टाप् भवद्भिरेव उक्तं न लोपः सिद्धो भवति। यथा सिद्धः नान्तमेव प्रातिपदिकमिदं
अदन्तन्नास्ति इति कथं टाप् प्रत्ययस्य प्राप्तिः इति प्रश्नः। समाधानं नलोपसुप्स्वर इति सूत्रे टापः परिगणनं नास्ति, तेन नियम अप्रवृत्या न असिद्धत्वं। जाग्रते पश्यन्तु, सुब्विधौ स्वरविधौ संज्ञाविधौ कृतिदुग्विधौ च नलोपः सिद्धः इति। एतेषु नाम सुबादिषु टापः परिगणनं नास्ति, अतः नियमस्य अप्रवृत्या असिद्धत्वं नास्ति। असिद्धत्वाभावे सिद्धोक्तमेव, नाम नलोपः जातः इत्युक्ते जातः एव, तेन नकारबुद्धिर्न भवति। यदा न भवति अदन्तत्वमेव, यदा अदन्तत्वं टाप् प्रत्ययः प्राप्तः, प्राप्तौ तत्र निषेधः उच्यते इति। इदं कथनं कदा इत्युक्ते इदञ्च कार्यकालपक्षे। एवं रीत्या कथनं, विवरणं, प्रतिपादनं। यथोद्देशे तु षड्भ्यो लुक् इति लुगर्थं नान्तसंख्यावाचकत्वसमानाधिकरणधर्मविशेषरूपस्य षट्त्वस्य अल्धर्मत्वाभावः। तत्र षट्त्वस्य स्थानिवद्भावेनापि सिद्धिः भवति। यथोद्देशपक्षे किं भवति इत्युक्ते षड्भ्यो लुक् इति लुगर्थं नान्तसंख्यावाचकत्वसमानाधिकरणधर्मविशेषरूपस्य षट्त्वस्य। षट्त्वं कदा भवति, षट्संज्ञा कदा भवति इत्युक्ते कोऽपि क्लेशः नास्ति। नकारान्तसंख्यावाचकत्वं यत्र यत्र तत्र षट्त्वम्। इदानीं पुनः वाक्यं शृण्वन्तु। नकारान्तसंख्यावाचकत्वसमानाधिकरणधर्मविशेषरूपं षट्त्वं। तच्च षट्त्वं यदि वर्तते तत्र अल्धर्मत्वं तत्र नास्ति षट्त्वे। कुतः इत्युक्ते पञ्चन् इति यः समुदायः वर्तते तस्मिन् समुदाये अयं धर्मः वर्तते। न एतावता षट्त्वम् अल्धर्मत्वेन नाश्रीयते। यदा अल्धर्मः न भवति षट्त्वमिति तर्हि अनलविधितनिषेधः अस्ति। निषेधस्य अभावे स्थानिवद्भावः वर्तते, अतः षट्त्वस्य स्थानिवद्भावेन निषेधः सिद्धः भवति। तेन तत्र प्राप्तस्य टापः निषेधः युज्यते। नाम कार्यकालपक्षे वा भवतु यथोद्देशपक्षे वा भवतु प्रकारः किञ्चिदिव भिन्नः स्यात्, किन्तु नलोपस्य तत्र असिद्धत्वाभावेन सिद्धत्वमेव इति हेतोः अदन्तत्वमस्ति। तेन अजाद्यदष्टावसूत्रेण टाप् प्रत्ययः प्राप्तः, तस्य निषेधः युज्यते एव। एवं स्थिते अयं निषेधः नाम न षट्स्वस्त्राद्भीतनिषेधः केवलं पञ्चनशब्दे इत्येव न। किं तर्हि प्रियपञ्चा द्रौपदी इत्यत्र तदन्तेऽपि प्रियाः पञ्च यस्याः सा प्रियपञ्चन् इति प्रातिपदिकम्। इदानीं षट्संज्ञा पञ्चन् इत्यत्रैव वर्तते, प्रियपञ्चन् इत्यत्र नास्ति। इति हेतोः न षट्स्वस्त्रादिभीतनिषेधः अत्र न प्राप्नोति इति तु न। अयं निषेधः तदन्तेऽपि प्रवर्तते। प्रियपञ्चा इत्यत्रापि न टाप् नापि ङीप्, प्रियपञ्चा प्रियपञ्चानौ प्रियपञ्चानः इत्येवं रीत्या नान्तत्वमत्र वर्तते। एवं स्थिते बाध्यसामान्यचिन्तापक्षः इति सम्प्रति विचार्यते। ऋण्येभ्यो ङीप् इत्यतः परं न षट्स्वस्त्रादिभ्यः इति सूत्रक्रमः। अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा इति कश्चन न्यायः। तदनुसारेण अयं निषेधः नाम न षट्स्वस्त्रादिभ्य इति सूत्रेण विहितः निषेधः ऋण्येभ्यो ङीप् इति सूत्रेण प्राप्तस्य ङीपः एव अयं निषेधः स्यात्। कुतः? अनन्तरत्वात्। अजाद्यदष्टापिति सूत्रं तु व्यवधानं नाम दूरे वर्तते इति हेतोः टापः निषेधः अनेन वक्तुं न शक्यते। अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा इति न्यायेन अयं प्रतिषेध। जाग्रते पश्यन्तु, अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा, विधिर्वा भवतु प्रतिषेधः वा। प्रकृते प्रतिषेधः कोऽसौ प्रतिषेधः? न षट्स्वस्त्रादिभ्यः इति
प्रतिषेधः टाप् ङीपोर् निषेधः अयं कुत्र प्रवर्तते इत्युक्ते अनन्तरत्वात् नाम अव्यवहितत्वात् ऋण्येभ्यो ङेभिसूत्रेण प्राप्तस्य ङीपः एव प्रतिषेधः स्यात् न तु व्यवहितस्य अजादिष्टावसूत्रेण प्राप्तस्य टापः इति। तथा च ऋण्येभ्यो ङी वषट्स्वस्रादिभ्यः इति एकयोगे कार्ये योगविभागः कृतः। इदानीं जाग्रते पश्यन्तु। अनया रीत्या अनन्तरस्य विदुरः भवति प्रतिषेधो वा इति वचनानुसारेण ङीपः एव अपवादः स्यात्, टापः निषेधः स्यात्, टापः नास्ति। सत्यं तर्हि ऋण्येभ्यो ङी अषट्स्वस्रादिभ्यः इति एकयोगे कर्तव्ये योगविभागः कृतः। अत्र जाग्रते परिशील्यताम्। तेन किं भवति बाध्यसामान्यचिन्तापक्षः आश्रयते। नाम बाध्यसामान्यचिन्तापक्षः आश्रयते नाम कोऽर्थः अनन्तरस्य विदुरः भवति प्रतिषेधो वा इति न्यायः अत्र न प्रवर्तते। यदा न प्रवर्तते ऋण्येभ्यो ङीप् इति सूत्रेण प्राप्तः ङीप् यथा अनेन सूत्रेण बाध्यः भवति नाम नषट्स्वस्रेभिः सूत्रेण एवं अजादिष्टापित सूत्रेण प्राप्तः टापपि तत्र बाधितो भविष्यति इति बाध्यसामान्यचिन्ता नाम बाध्यसामान्यचिन्तापक्षः बाध्यविशेषचिन्तापक्षः इति। नाम अनन्तरस्य विदुरः भवति प्रतिषेधो वा इति न्यायः आश्रियते चेत् बाध्यविशेषचिन्तापक्षः नाम अनेन सूत्रेण इदमेव सूत्रं बाध्यते न तु व्यवहितम् इति। यदा बाध्यसामान्यचिन्तापक्षे इत्याश्रियते चेत् व्यवहितस्यापि तत्र निषेधः भवति इति हेतोः स्वविषये प्राप्तस्य सर्वस्य निषेधः स्वविषये नाम पञ्चन् इत्यत्र यः यः प्राप्तः नाम यद्यत् कार्यं प्राप्तं ङीपि प्राप्तः टापपि प्राप्तः सर्वस्य निषेधः। अतः पञ्च इत्यत्र नकारलोपोत्तरं प्राप्तः यः टाप् तस्यापि अनेन निषेधः। एवञ्च स्त्रियां यत् प्राप्नोति तन्न इत्यर्थः। सम्प्रति दीक्षितमहाशयानाम् आशयः अयम्। एतावत् दीक्षितमहाशयानाम् आशयः कः इत्युक्ते ऋण्येभ्यो ङी वषट्स्वस्रादिभ्य इति एकयोगे कर्तव्ये योगविभागसामर्थ्यात् बाध्यसामान्यचिन्तापक्षः आश्रियते तेन ङीपः यथा निषेधः अनेन सूत्रेण क्रियते टापोपनिषेधः ङीप् यथा बाध्यते टापपि बाध्यते इति दीक्षितमहाशयानाम् आशयः। एवञ्च स्त्रियां यत् प्राप्नोति तन्न इत्यर्थः इति। अत एव स्त्रियां यत् प्राप्नोति तन्न इत्युक्तत्वात् अनौपधालोपिनो अनितरस्यां सूत्रेण प्राप्तः ङीप् वा डाबुभाभ्याम् अनितरस्यां सूत्रेण प्राप्तः डाब् वा सोऽपि न प्रवर्तते। ध्वनितमिदं नषट्स्वस्रादिभिः सूत्रे भाष्ये नाम अत्र बाध्यसामान्यचिन्तापक्षः आश्रियते तेन अयमर्थः सिद्ध्यति इत्यंशः नषट्स्वस्रादिभिः सूत्रे भाष्ये ध्वनितः। एवं स्थिते सम्प्रति नषट्स्वस्रादिभिः सूत्रे भाष्ये ध्वनितमिदम् इत्युक्तं। तत्र किञ्चित् प्रसङ्गात् भाष्यग्रन्थं परिशीलयामः। कस्यायं प्रतिषेधः नाम नषट्स्वस्रादिभिः सूत्रेण निषेधः उच्यते किल कस्य प्रतिषेधः नाम अनेन सूत्रेण कस्य प्रतिषेधो भवति किं बाध्यते इति चेत् ङीपनन्तरस्य प्रतिषेधः अनन्तरस्य ङीपः प्रतिषेधः भवति नाम अव्यवहितस्य ङीपः प्रतिषेधः। अथ इदानीं ङीपि प्रतिषिद्धे षट्संज्ञायाम् अन्ते लुप्ते टाबुत्पत्तिः कस्मान्न स्यात् अत इति प्राप्नोति। भवद्भिः किमुक्तं कस्यायं प्रतिषेधः इत्युक्ते अनन्तरस्य ङीपः प्रतिषेधः भवतु। तर्हि नकारस्य लोपे सति अन्ते लुप्ते अदन्तत्वमस्ति इति हेतोः अत इति प्राप्नोति अजादिष्टावसूत्रं टाप् प्रत्ययः प्राप्नोति इति चेत् असिद्धो न लोपः तस्य असिद्धत्वान् न भविष्यति। भोः अत्र निषेधे कर्तव्ये नकारलोपः असिद्धः नाम कोऽर्थः पुनः तत्र नकारबुद्धिः भवति।
यदा नकारबुद्धिर्भवति अदन्तत्वं नास्ति, अदन्तत्वाभावे तत्र टाप् प्रत्ययः नास्ति इति समाहितम्। तदानीमुक्तं परिगणितेषु कार्येषु न लोपो असिद्धः न चेदं तत्र परिगण्यते। भोः सुप् विधौ स्वरविधौ संज्ञाविधौ कुर्दिग्वधौ च न लोपो असिद्धः, तत्र अयं टाप् कुत्रापि नान्तर्भूतः इति चेत् इदमपि तत्र परिगण्यते। भोः तत्र टाप् विषयः अपि तत्र अस्ति एव। कथम् इत्युक्ते सुप् इति वर्तते किल, न लोप सुप् स्वर, सुप् इति यद् वर्तते नेदं प्रत्ययग्रहणं। सुप् इति शब्देन सोजसमोड् इत्यादना सूत्रेण 21 प्रत्ययाः ये उक्ताः तेषामत्र ग्रहणं न। किं तर्हि प्रत्याहारग्रहणम्, अतः सुबिति न प्रत्ययः किन्तु प्रत्याहारः। भोः सुबिति प्रत्याहारः इत्युच्यते क्वसन्निविष्टानां प्रत्याहारः इति चेत् प्रथमैकवचनात् नाम सु इत्यतः आरभ्य चाप् प्रत्ययपर्यन्तं यङश्चाप्, चाप् प्रत्ययपर्यन्तं यः तत्र यः पकारः वर्तते तावत्पर्यन्तं तत्र सुप् इति व्यवहारः। तत्र इदमन्तर्भूतम्, अतो न दोषः इति टाप् इति। यदि प्रत्याहारग्रहणं, भोः प्रत्याहारग्रहणम् इति भवता उच्यते चेत् प्रकृते दोषः वारितः, अभीष्टार्थः सिद्ध्यति, किन्तु यदि प्रत्याहारग्रहणम् इत्वे दोषो भवति बहुचर्मिका बहुवर्मिका प्रत्ययस्थात् कात् पूर्वसिदाप्यसुपः इति उक्तं। तत्र सुप् इत्युक्ते प्रत्याहारः इति भवता उक्तं, तत्र सुपः परो न चेत् इत्थं भवति। अत्र सुपः परे वर्तते, कुतः इत्युक्ते सुप् इति प्रत्याहारः इति भवता उक्तम्। अतः बहुचर्मिका नाम बहूनि चर्माणि यस्यां सा, एवं बहूनि वर्माणि यस्यां सा, बहुचर्मिका बहुवर्मिका इत्यत्र वस्तुतः इकारः श्रूयते किल, स च इकारः प्रत्ययस्थात् कात् पूर्वस्यादिदाप्यसुभ इति इकारः, किन्तु सः इकारः इदानीं न प्राप्नोति अशुभ इति प्रतिषेधात् इति। स्त्रियामिति वर्तते, स्त्रियां यत् प्राप्नोति तस्य प्रतिषेधः। भोः अत्र स्त्रियाम् इत्यधिकारः वर्तते, स्त्रियां यत् प्राप्नोति तस्य प्रतिषेधः। बहुचर्मिका इति इत्थं बहुवर्मिका इति इत्थं स्त्रीप्रत्ययविधायकं नास्ति इति हेतोः स्त्रियां यत् प्राप्नोति मङ्गीब् वा टाब् वा चाब् तत्र एवं प्रतिषेधः इति भाष्यम्। अत्र कैयटोपाध्यायः अर्थाश्रयप्राप्तिमात्रापेक्षोऽयं प्रतिषेधः इत्यर्थः। अतः षट्वरूप अर्थः अस्ति चेत् तदाश्रयप्राप्तिमात्रापेक्षा इत्युक्ते मात्रापेक्ष इत्यनेनैव सामान्यपक्षः नाम बाध्यसामान्यचिन्तापक्षः इति। अस्य सूत्रस्य स्त्रीत्वरूप अर्थाश्रयकार्यमात्रनिषेधकत्वं स्पष्टमेव। इदमपि दीक्षितमहाशयानां मतमेव एतावत्पर्यन्तमपि। अतः दीक्षितमतसमाश्रयणेन स्त्रियां यत् प्राप्नोति तन्न इत्युक्तत्वात् अत्र यथा ङीपः निषेधो भवति बाध्यसामान्यचिन्तापक्षस्य आश्रयणेन टापोऽपि तत्र निषेधः भवत्येव। परे तु अत्र बहिरङ्गासिद्धत्व अप्राप्तिः नलोपस्य तत्त्वाभावात् संज्ञाकृतबहिरङ्गत्वस्य अनाश्रयणात् पञ्चेत्यत्र तु स्त्रियां यत् प्राप्नोति तन्न इत्यर्थाश्रयेण बलात् भूतपूर्वषट्वाश्रयो निषेधः। अतएव षट्संज्ञायां नलोपासिद्धत्वस्य न फलम् इति नलोपसुस्वर इत्यत्र भाष्ये उक्तमित्याहुः। अयमाश्रयः परे तु इत्यारभ्य आहुः इति यावत् नागेशसिद्धान्तः। कौमुद्यां नलोपस्य असिद्धत्वात् इत्येव पाठः, न तु नलोपसुप्स्वर इति असिद्धत्वम् इति तु नास्ति, न भवेत्। भवतु पंच इत्यत्र नलोपस्य बहिरंगत्व अभावात् असिद्ध परिभाषायाः न प्राप्तिः। असिद्ध परिभाषा कदा भवति इत्युक्ते नलोपस्य बहिरंगत्वं भवति चेत् तदानीम् असिद्धं बहिरंगम् अन्तरङ्गे इति, किन्तु न अत्र प्राप्तिः। कुतः चेत्
पृच्छति नलोपस्य पदसंज्ञासापेक्षत्वेन असिद्धत्वमस्ति एव। भोः नलोपः प्रातिपदिकान्तस्य प्रातिपदिकसंज्ञकं यत् पदं तदन्तस्य नकारस्य लोपः इत्युक्ते नलोपः पदसंज्ञासापेक्षः, अतः असिद्धत्वे तत्र असिद्धत्वं भवत्येव चेत् समाधानम् उच्यते संज्ञाकृतं बहिरङ्गत्वं नाश्रीयते। असिद्धं बहिरङ्गम् अन्तरङ्गे इति परिभाषायाम् अन्तरङ्गे कार्ये कर्तव्ये बहिरङ्गम् असिद्धं भवति इत्युक्ते संज्ञाकृतं बहिरङ्गं वा अर्थकृतं बहिरङ्गत्वं वा नाश्रीयते इति। अत्र किं मानं? संज्ञाकृतं बहिरङ्गत्वम् अस्यां परिभाषा नाश्रीयते इत्यत्र किं मानम् इत्युक्ते कृतितुग्रहणम् अत्र मानम् इति। कथम् इत्युक्ते वृत्रहभ्याम् इति, नाम वृत्रं हतवान् इत्यस्मिन् अर्थे वृत्र इत्युपपदपूर्वक हन् हिंसायाम् इत्यस्मात् धातोः क्विप्च इति सूत्रेण क्विप् प्रत्यये कृते तस्य सर्वस्यापि लोपः, क्विपि तस्य सर्वस्य लोपः। वृत्रहन् अनन्तरं क्विबन्तत्वात् तत्र प्रातिसंज्ञा भवति, कुर्दन्तत्वेन परसंज्ञा भवति, तेन वृत्रहन् ततः तृतीय द्विवचनेभ्यां प्रति वृत्रहन् भ्यां नलोपः प्रातिपदिकसूत्र नकारस्य लोपः भवति वृत्रहभ्याम्। इदानीं प्रश्नः, अत्र प्रत्ययलोपे प्रत्ययलक्षणम् इति प्रत्ययलक्षणम् आश्रित्य वृत्रः इत्यद्वर्तते ह्रस्वान्तं, ह्रस्वस्य पिति कृति तुक् इति सूत्रेण तुक् प्रत्ययः प्राप्तः। तत्र तस्य तुकः अभावाय किं तत्र उक्तम् इत्युक्ते नलोपसुप्सरसंज्ञा तुग्विधिषु कृति, कृतिदुग्विधौ, नाम ह्रस्वस्य पिति कृति कृतितुक् इति शब्देन कः अर्थः स्वीकर्तव्यः सूत्रे इत्युक्ते ह्रस्वस्य पिति कृति इति सूत्रेण यः तुक् तत्र असिद्धत्वविचारः। तुकि कर्तव्ये नलोपस्य बहिरङ्गासिद्धत्वेनैव तुक् वारयितुं शक्यते। इदानीं कृतितुग्रहणं मास्तु, तर्हि कथं वार्यते इत्युक्ते अन्तरङ्गे तुगागमे कर्तव्ये बहिर्भूत पदसंज्ञा निमित्तकत्वेन बहिरङ्गस्य नलोपस्य असिद्धत्वात्, असिद्धत्वे ह्रस्वान्तत्व बुद्धिर्नास्ति नकारान्तत्व बुद्धिर्वर्तते, तेन तुकः प्राप्तिः नास्ति। अनया रीत्या वृत्रहभ्याम् इत्यत्र तुगागमवारण संभवे अत्र सूत्रे नाम नलोपसुस्वर इति सूत्रे पुनः कृतितुग्रहणं व्यर्थं। तद्व्यर्थं सत् किं ज्ञापयति इत्युक्ते संज्ञाकृतबहिरङ्गत्वस्य आश्रयेण नैव भवति। यदा आश्रयेण नास्ति अत्र अवश्यं तुगागमः प्राप्नोति, तद्वारणार्थं कृतितुग्रहणं कर्तव्यम् इति तदर्थः। तुग्रहणं व्यर्थं सत् संज्ञाकृतबहिरङ्गत्वस्य नासिद्धत्वं ज्ञापयति, तथा च असिद्धपरिभाषायाः अप्रवृत्त्या वृत्रहभ्याम् इत्यत्र तुक् प्राप्तः, तस्य तुकः निवर्ते सूत्रे कृतितुग्रहणम् इति तत्र परिभाषायाः प्रसङ्गः। प्रकृते पञ्चा इत्यत्रापि पदसंज्ञानिमित्तकत्वेन नलोपस्य असिद्धत्वं नास्ति। यदा नलोपस्य असिद्धत्वं नास्ति नलोपः सिद्ध एव, नाम नान्तत्वमेव। यदा नान्तत्वं भवति अदन्तत्वं नास्ति, अतः यदा अदन्तं नास्ति टापः तत्र प्रसङ्गः न इति। नाम एवं ङीपः निषेधस्तु, ङीप्रत्ययस्य निषेधः कथम् इत्युक्ते भाष्यप्रामाण्येन स्त्रीत्वरूप अर्थाश्रयकार्यमात्र निषेधकतायाः सिद्धत्वेन तद्बलात् भूतपूर्वं षट्त्वमादाय ङी प्रत्ययः तत्र निषिध्यते। एनं सर्वम् आशयं मनसि निधायैव परिभाषेन्द्रशेखरे उक्तं नागेशोपाध्यायैः। अत्र पंक्तिः सुष्ठु पश्यन्तु। यत्तु नलोपस्य षट्संज्ञायाम् असिद्धत्वात् पंच इत्यत्र नषडिति निषेधः इति तच्चिन्त्यं नलोपस्य षट्संज्ञा सापेक्षत्वेन बहिरङ्गत्वं वाच्यं तच्छन संज्ञाकृतबहिरङ्गत्वस्य अनाश्रयणात्। पूर्वमेदुक्तं स एव विषयः। पंचा इत्यत्र निषेधस्तु, तर्हि अत्र टाप्ङीपूर्वनिषेधः कथमित्युक्ते स्त्रियां यत्प्राप्नोति तन्न इति व्याख्यानसामर्थ्येन भूतपूर्वषट्त्वमादाय बोध्यं। नाम ङीप् निषेधो वा
टाप् निषेधो कथमित्युक्ते भूतपूर्वषट्त्वमादाय तत्र निषेधः इति बोध्यम् इति परिभाषेन्द्रशेखरे पङ्क्तयः। अत्र अस्मत् परमगुरुचरणाः नागेशगूढार्थदीपिकाकाराः एवम् अभिप्रयन्ति नषडित्यस्य अनन्तरस्य इति न्यायेन वृण्येभ्यैति प्राप्तङीप एव निषेधकत्वे केवलं नीपः एव निषेधः भवति चेत् वृण्येभ्यो ङीपषट्स्वस्रादिभ्यैति एकयोगेन तत्सिद्धौ पृथग्योगकरणम् अनर्थकं स्यात्। अतः तत्सामर्थ्यात् षट्संज्ञकेभ्यः स्वस्रादिभ्यश्च स्त्रियां यत् प्राप्नोति तन्न इति व्याख्याय व्यवहितस्यापि टापः अव्यवहितस्य ङीपः इत्येव नास्ति व्यवहितस्यापि टापः निषेधो वाच्यः नलोपोत्रं प्राप्तस्य टापः सः निषेधस्तु कार्यकालपक्षे भूतपूर्वगत्याश्रयणम् अन्तरा न सम्भवति इति तत्सामर्थ्येन भूतपूर्वं षट्त्वमाश्रित्य निषेधो वाच्य इति भावः इत्येवं रीत्या अस्मत् परमगुरुचरणाः व्याचक्षते। एतावता पञ्च इत्यत्र टाप्गीपूर्वनिषेधप्रकारः वर्णितः। एतावता दीक्षितानां मतेऽपि भाष्यं प्रमाणतया वर्तते, नागेशोपाध्यायानां मतेऽपि प्रामाण्यं वर्तते। किमत्र स्वीकर्तव्यमित्युक्ते दीक्षितमहाशयैः यद्भाष्यं प्रदर्शितं तत् एकदेशीयभाष्यमिति, नागेशोपाध्यायैः भूतपूर्वषट्त्वमादाय निषेधो वाच्यः इति यः विषयः तत्र प्रतिपाद्यते तत्र भाष्यं सिद्धान्तभाष्यमिति अङ्गीकर्तव्यम्। एतावता नषट्स्वस्रादिभेदसूत्रस्य व्याख्यानं सम्पन्नं। मनः इति सूत्रस्य लघुव्याख्यानम्। अष्टाध्यायं चतुर्थाध्यायस्य प्रथमे पादे 11 सूत्रमिदं मनः इति। अत्र नषट्स्वस्रादिभेदसूत्रात् न इत्यनवर्तते, वृण्येभ्यो ङीपिति सूत्रात् ङीपित्यनवर्तते। एतावता वृण्येभ्यो ङीपिति सूत्रेण प्राप्तस्य ङीपः अनेन सूत्रेण निषेधः विधीयते। तथा च मन्नन्तान्तात् ङीप् न, यथा दामा दामानु दामानः, डुदायि दाने इति धातुः, तत्र डु इत्यस्य इति संज्ञां दा एवं पापाने इति धातुः। अत्र आतो मनिन्क्वनिपश्च इति सूत्रेण मनिप्पु प्रत्ययः विधीयते। तत्र इकारपकरणमन्दलोपे मन् नाम दा मन् पा मन् इति स्थिते अत्र नान्तत्वाद् ङीप् प्रत्ययः प्राप्तः। वृण्येभ्यो ङीप् मन्नन्तमस्ति इति हेतोः मनः इति निषेधः तत्र ङीप् न भवति। दामा दामानु दामानः इति नकारान्त राजन् शब्दः यथा भवति तद्रीत्या अत्र प्रक्रिया। अत्र प्रश्नः, सीमन् शब्दे मन् नार्थवान्, भोः भवद्भिरुक्तं दामन् एवं पामन्, तत्र मन् अर्थवान्, किन्तु सीमन् इत्यत्रापि अयं निषेधः इष्टः, किन्तु अर्थवद्ग्रहणे नानर्थकस्य इति परिभाषानुसारेण सीमन् इति शब्दे विद्यमानः मन् अर्थवान् नास्ति इति हेतोः अत्र अयं निषेधो नास्ति। निषेधस्य अभावे अवश्यं ङीप् प्रत्ययः स्यात् इति आक्षेपः। तत्र समाधानम् उच्यते, भोः भवदुक्तं सत्यम्, अर्थवद्ग्रहणे नानर्थकस्य इति परिभाषा वर्तते, किन्तु तस्याः परिभाषायाः अपवादभूता परिभाषा वर्तते। अनिनस्पन् ग्रहणानि अर्थवता च अनर्थकेन च तदन्तविधिं प्रयोजयन्ति इति। अनिनस्पन् ग्रहणानि, अन् इन् अस् मन्, अत्र अन्ते यत्र श्रूयन्ते अन्नन्तं वा इन्नन्तं वा असन्तं वा मन्नन्तं वा, अनर्थकस्यापि तत्र ग्रहणम् इति। यथा राज्ञा इति वर्तते, राजन् इत्यत्र अन् अर्थवान्, सीमन् इत्यत्र अन् अर्थवः नास्ति, अथापि राज्ञा इत्यत्र यथा अल्लोपनः इति सूत्रेण अर्थवतः अनहाकारस्य लोपो भवति, सीमन् इत्यत्र अनर्थकस्यापि अनहाकारस्य लोपो भवति। एवम् इन् दण्डी इत्यत्र दण्डः अस्य अस्ति इत्यस्मिन् अर्थे अत इन् ठनवि सूत्रे इन् प्रत्ययः उक्तः दण्डिन् इत्यत्र। दण्डिन् इत्यत्र इन् अर्थवान्, वाग्मिन् इत्यत्र वाचोग्मिनिः सूत्रेण ग्मिनि प्रत्ययः उक्तः, तत्र ग्मिनेव अर्थवान्, इन् अर्थवान् नास्ति। अथापि इन्हन् पुरुषार्याणां शौ इति नियमः यः उक्तः, दण्डी इत्यत्रैव वाग्मिन् इति शब्देपि भवति। अन् इन् अस् सुपयस् नाम सुपयस् इति शब्दे अस् इति यद्वर्तते सत् अर्थवान्, किन्तु सुश्रोतस् शब्दे अस् नार्थवान्। अथापि अत्वसन्तस्य च धातौ इति सूत्रेण हितः उपधायाः दीर्घः सुपयस् शब्दे नाम
सार्थके यथा भवति एवम् अनर्थके सुस्रोतस् इत्यत्र भवति। एवं नाम अन् इन् अस् मन् सुशर्मन् इत्यत्र यथा मनः इति निषेधः भवति, सुप्रथमन् इत्यत्र अनर्थके मन् इत्यत्र निषेधः भवत्येव इति तस्याः परिभाषायाः अर्थः। अतः भवतः प्रश्नस्य समाधानम् एवंरीत्या भवति। सीमन् शब्दे मनः अनर्थकत्वेपि तत्र मनः इति निषेधः भवत्येव। अनन्तरम् अनो बहुव्रीहेः इति सूत्रं, तस्य व्याख्यानं, लघुव्याख्यानम्। अष्टाध्याय्यां चतुर्थाध्यायस्य प्रथमे पादे 12मिदं सूत्रम् अनो बहुव्रीहेः इति। अत्रापि वृण्येभ्यो ङीबित्यतः ङीबित्य न वर्तते, न षट्सूत्राविधि सूत्रात् न इत्यन वर्तते। इदमपि ङीप् निषेधबोधकं, यथा मनः इति ङीप् निषेधबोधकं तद्वत् अत्र अनः इति बहुव्रीहेर्विशेषणं। तेन येन विधि तन्दस्य सूत्रानुसरण तदन्तविधिः अन्नन्तात् बहुव्रीहेर्नङीप् बहुयज्वा। अत्र बहवः यज्वानः यस्यां नगर्यां सा इत्यस्मिन् अर्थे बहुजस् यज्वञ्जस् इति स्थिते अनेकमन्यपदार्थसूत्रेण बहुव्रीहि समासः कुर्दति समासस्य प्रातिसंज्ञा सुपो धातुपरसूत्रेण सुब्लुकि बहुयज्वन् नान्तं वर्तते। नान्तत्वात् ऋण्येभ्योगमिति सूत्रेण स्त्रियां ङी प्रत्ययः प्राप्तः, किन्तु अन्नन्तः यः बहुव्रीहिः बहुयज्वन् अन्नन्तः अस्ति बहुव्रीहिश्चास्ति हेतोः अत्र ङीप् निषिध्यते, तेन बहुयज्वा इति भवति। अत्र लघुशब्देन शेखरकारैः उभयं मिलित्वा व्याख्यातं। मनः नङीबिति अयं नाम मनः इति निषेधः, अनः इति च नाम अनो बहुव्रीहि इति निषेधस्य उक्तरीत्या डाप् ङीपोः उभयोरपि निषेधः। एतेन सीमभ्यां बहुयज्वभ्यां बहुधीवभ्याम् इत्यत्र डाब् ङीपोरभावे नलोपे टाप् दुर्वारः इत्यपास्तम्। किमुक्तमत्र टाप् ङीपोरभावे नलोपे सति टाप् प्रत्ययः दुर्वारः इत्यपास्तं। कुतः इत्युक्ते टाप् ङीपोरुभयोरपि तत्र निषेधः इति अयमाशयः। अयम् इत्युक्ते मनः इति निषेधः, अन इति च इत्युक्ते अनोबोहुरिति निषेधश्च उक्तरीत्या स्त्रियां यत् प्राप्नोति तन्न अत्रापि पूर्वं यथा न षट्स्वस्त्रादिभिः तत्र उक्तं स्त्रियां यत् प्राप्नोति यन्न इति, इदानीम् अत्र पङ्क्तौ नागेशस्य उक्तरीत्या इत्युक्ते स्त्रियां यत् प्राप्नोति तन्न इत्यर्थः आश्रयणेन न भूतपूर्वगत्या टाप् ङीपोरुभयोरपि नाम अजादष्टावसूत्रिण्यः टाप् वृण्येभ्यो सूत्रिण्यः ङीप् उभयोरपि निषेधः निषेधविधायकः। एतेन नाम उभयोः निषेधविधानेन सीमभ्यां बहुयज्वभ्यां बहुधीवभ्याम् इत्यादिषु उदाहरणेषु डाप् ङीपोरभावे नाम डापः ङीपश्च अभावपक्षे नान्तत्वेन नकारलोपे अजादष्टावसूत्रेण टाप् प्रत्ययः दुर्वारः इति न स्त्रियां यत् प्राप्नोति तन्न इति निषेधात् उभयोरपि डाप् ङीपोः अनेन निषेधः भवति टापः इत्यस्यापि इति अत्र मनः अनो बहुव्रीहि इति सूत्रद्वयस्य नागेशोपाधि इत्यं तत्र व्याख्या विहिता। अनया रीत्या अस्मिन् पाठे पञ्चा इत्यत्र न षट्स्वस्त्रादिभिः इति सूत्रेण टाप् ङीपोर्वारणं, प्रियपञ्चा द्रौपदी इत्यत्र तदन्तेव निषेधः, एकयोगे कर्तव्ये योगविभागेन स्त्रियां यत् प्राप्नोति तन्न इत्यर्थसिद्धिः, अस्मिन् अर्थे नषडिति भाष्य प्रामाण्यम् इत्यादिकं दीक्षितरीत्या व्याख्यातं। परे तु मते भूतपूर्वगत्या षट्संज्ञामाश्रित्य ङीप् निषेधः, संज्ञाकृतबहिरङ्गत्वस्य अनाश्रयणं, तत्र परिभाषेन्द्रशेखरपङ्क्तीनाम् उद्धरणम्, एतावता पञ्चा इत्यत्र टाप् ङीपोरुभयोः विचारः समाप्तः। ततः मनः अनो बहुव्रीहि सूत्रद्वयस्यापि विचारः शेखररीत्या सम्पन्नः इति शम्।